श्रीगणेशाय नमः अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकर्षिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीता शक्तिः श्रीरामचन्द्रप्रीत्यर्थे श्री जपे विनियोगः अथ ध्यानम् ध्याये धृतशरधनुषम् बद्धपद्मासनस्थम् पीतम् वासोवसानम् नवकमलदलस्पर्धिनेत्रम् प्रसन्नम् वामाङ्कारूढसीता मुखकमल मिलल्लोचन नीरदाभम् नानालङ्कार दधतमुरुजटां दधतमुरुजटाम् रामचन्द्रम् इति ध्यानम् रघुनाथस्य शतकोटि एकैकमक्षरम् एक पूसाम् महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामौ रामौ राजीवलोचनम् जानकी लक्ष्मणोपेतम् जटा मुगुटमण्डितम् सासि तू न स्वलीलया जगत्रातुम् आविर्भूतमजम् विभुम् रामरक्षाम् पठे प्राज्ञः पापघ्नीम् शिरो मे राघवः पातु भालन्दशरथात्